ఓం శ్రీ సాయిరామ్. వేద పురుషుడైన భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య పాదార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ఈనాటి వేదం శిక్షణ తరగతికి అందరినీ సాదరంగా ఆహ్వానం పలుకుతున్నాం. ఈనాడు మనం నేర్చుకోబోయే మంత్రం మంత్రపుష్పం. మరి ఇక ఆలస్యం చేయకుండా క్లాస్లోకి వెళ్దాం. ముందుగా మనం గణపతి ప్రార్థనతో కార్యక్రమాన్ని ప్రారంభించుకుందాం. गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. మనం ఒక్కొక్క లైన్ని నేర్చుకుందాము. నేను ఒకసారి చెప్తాను, మీరు తిరిగి 2 సార్లు దాన్ని రిపీట్ చేయండి. ఓం యోపాం పుష్పం వేద ॐ योपां पुष्पं वेद ॐ योपां पुष्पं वेद పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి पुष्पवान् प्रजावान् पशुमान् भवति पुष्पवान् प्रजावान् पशुमान् भवति చంద్రమా వా అపాం పుష్పం चन्द्रमा वा अपां पुष्पम् चन्द्रमा वा अपां पुष्पम् పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి पुष्पवान् प्रजावान् पशुमान् भवति पुष्पवान् प्रजावान् पशुमान् भवति య ఏవం వేద य एवं वेद य एवं वेद యోపామాయతనం వేద योपामायतनं वेद योपामायतनं वेद ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति అగ్నిర్వా అపామాయతనం अग्निर्वा अपामायतनम् अग्निर्वा अपामायतनम्. ఇక్కడ మనం కొంచెం జాగ్రత్తగా గుర్తించినట్లయితే అగ్నిర్వా అనే పదంలోని ఆకి మాత్రమే అనుదాత్తం ఉంది, మిగతా 2 ఉదాత్తలు. కాబట్టి మనం అగ్నిర్వా అపామాయతనం अग्निर्वा अपामायतनम् अग्निर्वा अपामायतनम् ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति యోగ్నేరాయతనం వేద योऽग्नेरायतनं वेद योऽग्नेरायतनं वेद ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति आपो वा అగ్నేరాయతనం आपो वा अग्नेरायतनम् आपो वा अग्नेरायतनम् ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति య ఏవం వేద य एवं वेद
य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति वायुर्वा अपामायतनं वायुर्वा अपामायतनं वायुर्वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यो वायोरायतनं वेद यो वायोरायतनं वेद यो वायोरायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै वायोरायतनम् आपो वै वायोरायतनम् आपो वै वायोरायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् ఇక్కడ మనం జాగ్రత్తగా చూసుకున్నట్లయితే అసౌ వై తపన్నపా పాకి స్వరితం ఉన్నది, అది మనం జాగ్రత్తగా చెప్పాలి. అసౌ వై తపన్నపామాయతనం असौ वै तपन्नपामायतनम् असौ वै तपन्नपामायतनम् ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति यो मुष्यतपत ఆయతనం వేద यो मुष्यतपत आयतनं वेद यो मुष्यतपत आयतनं वेद ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति आपो वा अमुष्यतपत ఆయతనం आपो वा अमुष्यतपत आयतनम् आपो वा अमुष्यतपत आयतनम् ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद ఆయతనవాన్ భవతి आयतनवान् भवति చంద్రమా వా అపామాయతనం चन्द्रमा वा अपामायतनम् चन्द्रमा वा अपामायतनम् ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति యశ్చంద్రమస ఆయతనం వేద यश्चन्द्रमस आयतनं वेद यश्चन्द्रमस आयतनं वेद ఆయతనవాన్ భవతి आयतनवान् भवति आयतनवान् भवति आपो वै చంద్రమస ఆయతనం आपो वै चन्द्रमस आयतनम्
आपो वै चन्द्रमस आयतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति नक्षत्राणि वा अपामायतनम् नक्षत्राणि वा अपामायतनम् नक्षत्राणि वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति यो नक्षत्राणामायतनं वेद यो नक्षत्राणामायतनं वेद यो नक्षत्राणामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आपो वै नक्षत्राणामायतनम् आपो वै नक्षत्राणामायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योपामायतनं वेद योपामायतनं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति पर्जन्यो वा अपामायतनम् पर्जन्यो वा अपामायतनम् पर्जन्यो वा అపామాయతనం. ఇక్కడ మనం జాగ్రత్తగా ఉండాలి. పర్జన్యోవా దగ్గర పాకి అనుదాత్తము, న్యోకి అనుదాత్తము, జాకి మాత్రమే మనకి ఉదాత్తం ఉన్నది. సో చెప్పినప్పుడు పర్జన్యోవా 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 అపామాయతనం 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 పర్జన్యోవా అపామాయతనం పర్జన్యోవా అపామాయతనం పర్జన్యోవా అపామాయతనం. ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి. యః పర్జన్యస్యాయతనం వేద యః పర్జన్యస్యాయతనం వేద యః పర్జన్యస్యాయతనం వేద ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి. ఆపో వై పర్జన్యస్యాయతనం ఆపో వై పర్జన్యస్యాయతనం ఆపో వై పర్జన్యస్యాయతనం. ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి. య ఏవం వేద య ఏవం వేద య ఏవం వేద యోపామాయతనం వేద యోపామాయతనం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి. సంవత్సరో వా అపామాయతనం సంవత్సరో వా అపామాయతనం సంవత్సరో వా అపామాయతనం. ఆయతనవాన్ భవతి ఆయతనవాన్ భవతి
आयतनवान् भवति यः संवत्सरस्यायतनं वेद यः संवत्सरस्यायतनो वेद यः संवत्सरस्यायतनो वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आपो वै संवत्सरस्यायतनम् आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति य एवं वेद य एवं वेद य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद योऽप्सुनावं प्रतिष्ठितां वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति प्रत्येव तिष्ठति प्रत्येव तिष्ठति ॐ राजाधिराजाय प्रसह्य साहिने ॐ राजाधिराजाय प्रसह्य साहिने ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वै नमो वयं वै नमो वयं वै श्रवणाय कुर्महे श्रवणाय कुर्महे श्रवणाय कुर्महे नमो वयं वै श्रवणाय कुर्महे नमो वयं वै श्रवणाय कुर्महे नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय समे कामान् कामकामाय समे कामान् कामकामाय मह्यं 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 समे कामान् कामकामाय मह्यं समे कामान् कामकामाय मह्यं समे कामान् कामकामाय मह्यं कामेश्वरो वै कामेश्वरो वै कामेश्वरो वै श्रवणो ददातु श्रवणो ददातु श्रवणो ददातु कामेश्वरो वै श्रवणो ददातु कामेश्वरो वै श्रवणो ददातु कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय कुबेराय वै श्रवणाय कुबेराय वै श्रवणाय महाराजाय नमः महाराजाय नमः महाराजाय नमः ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः ఇప్పటి వరకు మనం చెప్పుకున్న ఈ మంత్రపుష్పం మంత్రాన్ని ఒకసారి కలిపి కొంచెం హై శృతిలో మనం చెప్పుకుందాము. योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद
आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे स मे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ శాంతి శాంతి శాంతి. ఈనాటి ఈ వేదం శిక్షణ తరగతిని ఇంతటితో ముగిద్దాం. ముగించే ముందు క్షమా ప్రార్థనా మంత్రాన్ని చెప్పుకుందాం. వచ్చే వారం మరొక చక్కని వేదమంత్రంతో తిరిగి మళ్ళీ కలుసుకుందాం.
ॐ यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर। हरिः ओं तत्सत् श्री साईश्वरार्पणमस्तु। ॐ शान्ति शान्ति शान्तिः।